नमस्कारः। ई स्नातकोत्तर पाठशालायामस्यां भवतां हार्दिकं स्वागतम्। अहं डॉक्टर उपेन्द्र भार्गवः। अद्य वयं ज्योतिषगणितम् इति विषयमधिकृत्य अस्य विषयस्य 11तमपत्रस्य सिद्धान्ततत्त्वविवेकस्य प्रथमखण्डस्य 19तमं पाठं पठिष्यामः। अस्य पाठस्य नाम आसन्नमूलम्। वर्ग प्रकृति मध्ये वर्गः मूलं मूलानयनं च अस्माभिः क्रियते। तत्र मूलस्य आनयन विषये एव मूलस्य वास्तविकम् आनयनं पुनश्च आसन्नमूलस्य च आनयनम् अस्माभिः कर्तव्यं भवति। अतः तद् आसन्नमूलस्य कीदृशं स्वरूपं कथं च तस्य आनयनं भवति, काश्च संख्याः तत्र अभिमताः इत्येतेषां समेषां विषये अस्माभिः पाठेऽस्मिन् बृहद्रूपेण पठ्यते। अस्य पाठस्य अध्ययनस्य कानिचन उद्देश्यानि अपि सन्ति। अतः अस्य पाठस्य अध्ययनेन भवान् आसन्नमूलस्य स्वरूपविषयप्रतिपादने नैपुण्यं प्राप्स्यति। सिद्धांत तत्त्वविवेकान्तर्गतानां ग्रहगणितीय विषये आगतानां च वर्ग अवर्गात्मक समाधानं प्रश्नोत्तरमाध्यमेन कर्तुं शक्यते। अवर्गाङ्कस्य मूलानयन सुगमेनैव ज्ञास्यति। वर्गसमीकरणे गणितीय विषयमधिकृत्य तस्य कृत्स्नगणितीय प्रक्रिया ज्ञाने दक्षतां प्राप्स्यति। भास्कराचार्य मत प्रतिपादने दक्षो भविष्यति। ब्रह्मगुप्त मतेपि आसन्नमूलानयने चतुरः भविष्यति। अस्य पाठस्य परिचयं किञ्चित् वयं पठामः। तेन अस्य आरम्भिकं स्वरूपमेव स्पष्टं भवति। तत्पाठपरिचयः। अस्मिन् पाठे वर्णविधिकथनम् इति सम्यक्तया वर्णितम्। अथ मूलानयनकथनं तस्य आनयनं कथमिति विशेषरूपेण प्रतिपादितम्। भास्कराचार्यवत् आसन्नमूलं भास्कराचार्यवत् आसन्नमूलस्य आनयनं च इत्यपि प्रदर्शितम्। अपूर्व आसन्नमूलानयनम् इति प्रकारेण तत् प्रदत्तमस्ति। वर्गस्वरूप प्रदर्शनपूर्वकं मूलानयनम् इति विशेषतया प्रस्तुतम्। अथ सावयवाङ्कस्य मूलानयनम् इति प्रकारेण तत् प्रदत्तमस्ति। अथ अवर्गाङ्कस्य मूलानयन विचारः इति सम्यक्तया प्रतिपादितम्। आदौ जिज्ञासा जायते यत् को नाम वर्गः। तदुच्यते समद्विघातः वर्गः कथ्यते। भास्कराचार्येणापि लीलावत्याम् उक्तम् समद्विघातः कृतिरुच्यतेऽथ स्थाप्योऽन्त्यवर्गो द्विगुणान्त्यनिघ्नाः स्वस्वोपरिष्टाच्च तथा परेङ्कास्त्यक्त्यान्तमुत्सार्य पुनश्च राशिम् इति। भवतु नाम इदानीमस्य उदाहरणरूपेण किञ्चित् सखेनवानां च चतुर्दशानां ब्रूहि त्रिहीनस्य शतत्रयस्य पंचोत्तरस्याप्ययुतस्य वर्गं जानासि चेद्वर्गविधानमार्गम् इति। अत्र भास्कराचार्यः प्रश्नोत्तरमाध्यमेन वर्गाणां विवेचनं करोति। तन्न्यासः 9 14 2 9 7 1 0 0 0 5 इति एतेषां यथोक्तरूपेण करणेन जाताः वर्गाः। यथा 9 इत्यस्य वर्गः 9 गुणिते सति 81 नाम नवानां वर्गः 81। 14 इत्यस्य 14 गुणिते सति 1 9 षट् अर्थात् 96 14 संख्यायाः वर्गः भवति। पुनश्च 2 9 7 अर्थात् 97 इत्यस्य वर्गः अनया संख्यया एव गुणिते सति 8 8 2 0 9 इति भवति। एवं प्रकारेण 1 0 0 0 5 इत्यस्याः संख्यायाः वर्गः
अनया संख्यया एव गुणिते सति एकं शून्यं शून्यं एकं शून्यं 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 द्विपञ्च एतावन्मितं भवति। भवतु नाम इदानीम् अस्य पाठस्य कानिचन पारिभाषिकपदानि ज्ञेयानि। प्रथमं रेखात्मकमूलं, तत्तु करणीगतावर्गाङ्काः। द्वितीयं सावयवः, तत्तु अग्रिमावयवसहितो पूर्णाङ्कः। तृतीयं व्याघ्रफलं, विगतः निर्गतः अग्रिम अवयवः यस्मात् तस्य फलम् अर्थात निरवयवादिफलम् इति। अग्रिमं पदम्, पदं नाम वर्गमूलम्। पुनश्च कृतिः, समद्विघातः कृतिरुच्यते। यथा द्विगुणितं सत् चत्वारः, त्रिगुणिते सति 9, चत्वारः चतुर्गुणिते सति 16। अर्थात द्वयस्य वर्गः 4, त्रयस्य वर्गः 9, चतुर्णां वर्गः 16। अस्य किञ्चित् वृत्तचित्रम्। आसन्नमूलानयन विमर्शः। अत्र अवर्गाङ्कः, वर्गमूलम्, आसन्नमूलं, वर्गाङ्कः इति। पाठसम्बद्धः शास्त्रे प्रदत्तः मूलश्लोकः अवधानेन ध्यातव्यः। स्वासन्नमूलेन हृतादवर्गाल्लब्धिस्तदासन्नपदैक्यखण्डम् यत्तत्स्फुटासन्नपदेन सूक्ष्मं तद्वत्स्फुटासन्नपदं मुहुः स्यात् इति। भवतु इदानीम् अस्य श्लोकस्य सरलार्थः ज्ञेयः। आसन्नमूलेन हृतात् अवर्गाङ्कात् या लब्धिः तस्याः आसन्नपदस्य च यदैक्यं तस्य खण्डं दलं यत् तत्तेन स्फुटासन्नपदेन हृतादवर्गाङ्कात् लब्धिः या तस्याः स्फुटासन्नपदस्य च यत् दलं तत् सूक्ष्मासन्नपदं ततोपि मुहुः स्फुटासन्नपदं स्यात्। इदानीम् अस्य किञ्चित् प्रवेशार्थम् अस्य उपपत्तिः ज्ञातव्या। तत्र तावत् कल्प्यते अवर्गाङ्कः अ, अस्य किल रेखात्मकं तावत् पदं प तथा पवर्गः इत्यस्य अ अथवा अ अस्य आसन्नमूलं तु क, परन्तु अत्र क इति न्यूनं प इत्यनेन। अतः प ऋणं क तत्फलम् इ, क इति फलं प ऋणम् इ इत्यस्य। अत्र विचार्यते अ चतुर्भक्तं प भवति। अथ यदा हरः यदि क तदा लब्धिः अ अंशः क हरः, तत्तुल्यं पवर्गः क भक्तः, तदपि तुल्यं पवर्गः प ऋणम् इ इत्यनेन भक्ते सति। भवतु नाम इदानीं पवर्गः ऋणम् इ वर्गः धनम् इ वर्गः तत् प ऋणम् इ इत्यनेन भक्ते सति तुल्यतां याति प धनम् इ, तस्य कोष्ठकं प ऋणम् इ, तदपि कोष्ठकबद्धं धनम् इ वर्गः तत् प ऋणम् इ इत्यनेन भक्ते सति तज्जातं प धनम् इ वर्गः प ऋणम् इ इत्यनेन भक्तः। अतः अत्र स्वरूपदर्शनात् स्पष्टमस्ति यत् अवर्गाङ्को हि आसन्नमूलेन भक्तः तदा लब्धिस्तु वास्तवरेखात्मक पदान्तयोर्मध्ये पदयोः अन्तरमितात् अधिकान्तरिता वास्तवरेखात्मकमूलात् इति। अतोऽत्र आसन्नपद तल्लब्ध्योश्च योगार्धं वास्तवपदादधिकं पूर्वासन्नपदापेक्षया निकटवर्ती च अत एव सूक्ष्मं भविष्यति। तथा च ल धनम् आप द्विविभक्तं तत्तुल्यम् एकं द्विभक्ते सति। प धनम् इ वर्गः
प ऋणम् इ इत्यनेन भक्तः तज्जातं धनं प ऋणम् इ इत्येकसूत्रम्। पुनश्च एकं द्विभक्तं तत् द्वि प धनम् इ वर्गः प ऋणम् इ इत्यनेन भक्तः तत् कोष्ठकम्। तत्तुल्यं प धनम् इ वर्गः तस्य द्वि प ऋणम् इ इत्यस्य भक्ते सति, परन्तु अत्र यतः प ऋणम् इ तावदग्रे प धनम् इ धनम् इ वर्गः धनं प ऋणम् इ इत्यधिकं भवति प धनम् इ वर्गः द्वि प ऋणम् इ इत्यनेन भक्तात्। अतः ल इत्यधिकं यो एकं भक्ते द्वि इत्यनेन इत्यस्य योगार्धेन भक्ते अवर्गाङ्के लब्धिरासन्न मूलादधिका रेखात्मक मूलादल्पा च, अतः पुनः हरलब्ध्योर्योगार्धं पूर्वापेक्षया रेखात्मकासन्नं जातम्। पुनरेवं पुनः कृतेन्ते रेखात्मक पदासन्न ज्ञानं भवति इत्येवम् एतत् उपपद्यते। इत्थम् अग्रे च इत्थं व्यक्ते च गणिते प्रोक्तम अव्यक्तके तथा रूपयुक्तस्य वर्णस्य कृतो तद् रूपवर्णयोः वर्गौ तद्विघ्नघातश्च तद्वर्गान् मूलसाधनं तद्रूपवर्णकृत्योश्च पदयार्द्विघ्न संघतिः। यदि तत्र स्थिता तर्हि ते पदे एव खण्डके स्वपदस्येति तन्मूलं स्वीयं खण्डद्वयात्मकम् इति। इत्थं पूर्वश्लोकोक्तरीतिः व्यक्तगणिते ज्ञेया तथा अव्यक्तके गणिते तु वक्ष्यमाणो विधिः यथा या एकं धनम् एकं तस्य सम्पूर्णकोष्ठवर्गः इति। तस्य लब्धिः या वर्गः एकं धनं द्विया धनम् एकम्, अतः मूलमपि या एकं धनम् एकम् इति। अथ इदानीम् आसन्नमूलानयनं कर्तव्यम्। तस्य आसन्नमूलानयन विधेः शास्त्रीयः श्लोकः अवधानेन द्रष्टव्यः। षष्टिवर्गगुणादङ्कान् मूलं ग्राह्यं यदागतं सैकशेषं षष्ठिगुणं द्विघ्निर्पदोद्धृतं लब्धमागतमूलस्य अवयवश्चेति तत्पदं षष्टिभक्तं सावयं स्वीयमासन्नमूलकम् इति। अथ अवर्गाङ्कस्य वस्तुतो निरवयवं सावयवं चाङ्कात्मकं मूलं नहि भवति इति पुरस्तात् स्वयमपि ग्रन्थकर्त्रा प्रतिपादितमेव। तथा करणग्रन्थादौ व्यवहारप्रवर्तनाय सर्वनाशात् स्वल्पनाशोऽपि वरमिति न्यायात् तस्यासन्न सावयवमूलानयनमत्र क्रियते। यथा अवर्गाङ्कः अ, अत्र कलादौ घट्यादौ च षष्ट्यव्यवगहन व्यवहारात् इ षष्टि प्रकल्प्य ततः महतेष्टेन वर्गेण इत्यादिना कर्तव्यम्। अ इत्यस्य पदम् एकं षष्टिभक्तम्, अग्रे च 3 षट् 0 0 आ इत्यस्य पदम्, तच्च आ षष्टिभक्तं तस्य च सम्पूर्णस्य पदमिति। अत्र अ इति स्वीकृतम्। अस्यासन्न पूर्ववर्गमूलं मु इति। तथा च अ अस्य वास्तवमूलं मु धन या एकम् इति। अतः अवर्गः मूलवर्गः धनं द्वि मूलं या धन या वर्गः। ततः अवर्गः ऋणं मूलवर्गः तत्तुल्यं द्वि मूलं या धन या वर्गः। अत्र अवर्गः ऋणं मूलवर्गः तत्तुल्यं शेषः पुनश्च शेषः। शेषः तत्तु द्वि इति। मूलं या धनं या वर्गः अथात्र स्वल्पान्तरात् एकम् इति या कल्पितम्। इत्येवं प्रकल्प्य केवलं या वर्गः अत्र एवेकं या मानमुत्थाप्य ततः शेषः द्वि मूलं या धनं या पक्षयोरनयोः क्रमेण एकम् इति या स्वीकृतम्। इमौ संयोज्य शेषं धनम् एकं तत् द्वि मूलं या धनं द्वि या
तत्तुल्यं या द्विमूलं धनं द्वि या एकं तच्च शेषं धनम् एकं द्विमूलं धनं द्वि इत्यनेन भक्तम्। इदं वास्तव अवास्तव मूलानन्तरं तेन वास्तव मूलं मूलं धनं शेषं धनम् एकं तद्द्विमूलं धनं द्वि इत्यनेन भक्ते सति अ इत्यस्य पदम् एकं षड्भक्तं मूलं धनं शेषं धनम् एकः तद्द्विमूलं धनद्वि इत्यनेन भक्ते सति सम्पूर्णस्य कोष्ठकं स्वीकृत्य अत्र मूलान्तरस्य स्वरूपाल्पत्वात् षष्टिगुणं विधायाधयो अवयवः साध्यः इति उपपन्नं भवति। भवतु नाम इदानीम् अग्रे अथ वर्गाङ्कभिन्नानां सदस्त्याङ्कात्मकं पदम् इति भ्रमो विमूढानां बहूनामस्ति तत्र तु सूक्ष्मं कुट्टकरीत्या तं विचारं शृणु तत्त्वतः इति वदति आचार्यः। आर्यभास्करमुख्यैस्तु पूर्वैर्नैव कृतोऽस्ति यः इति अस्य किञ्चित् सरलार्थः ज्ञेयः। मूलं तावत् द्विविधं रेखात्मकम् अङ्कात्मकं चेति। तत्र रेखात्मकं मूलं येषां ते तु अवर्गाङ्काः वर्गाङ्काश्च, अङ्कात्मकं मूलं येषां ते तु वर्गाङ्काः एव। यथा भूवेदनवादयः 1 4 9 16 25 इति येषां च अङ्कात्मकं मूलं न विद्यते। ते तु अवर्गाङ्काः 2 3 5 2 3 5 तस्मात् वर्गाङ्कस्य पदद्वयस्य अवर्गाङ्कस्य एकं रेखात्मकं पदमिति। ननु अवर्गाङ्कानां मध्ये यथा पञ्चानां मूलानयन विचारे द्विराशिवर्गः पञ्चाल्पः त्रिराशिवर्गाः पञ्चाधिकः इति मूलाधिक्यकल्पने च वर्गाधिक्यदर्शनात् पूर्वदृष्टन्यूनवर्गादन्तरमेकस्मात् दृष्टाधिकवर्गस्य तत्समत्वं विना अनुपपन्नत्वात् द्विराशेरधिकाङ्केषु निराशेः न्यूनाङ्केषु यः कश्चिदङ्कावयवः सदस्ति तं सूक्ष्मधिया संगृह्य तद्वर्गोऽपि पञ्चसमः स्यात्। कथं तत्र तन्मूलासम्भवो युक्ताभावादिति। यत्तु अवर्गाङ्कानां 2 3 5 इत्येतेषां मूलमुच्यते तदभिन्नं भिन्नं वा। अभिन्नवर्गे वर्गाङ्करूपत्वात् एतेषां तु अवर्गरूपत्वात् अभिन्नमूलासम्भवः अथ भिन्नाङ्कः स्वगुणितो भिन्नत्वं न जहाति इति युक्त्या सुप्रसिद्धत्वात् भिन्नाङ्कवर्गे भिन्नत्वावश्यं भावात् एतेषां तु अभिन्नत्वात्। यद्वा यो हि यं निःशेषं हरति तद्वर्गोऽपि निःशेषं हरति इति द्विरोधेन यो हि यं न हरति निःशेषं तद्वर्गोऽपि न तद्वर्गं निःशेषं हरति इति निश्चयात् भिन्नाङ्कवर्गे भिन्नत्वा हानिः। यथा 5 अयं 14 एनं निःशेषं न हरति इति पूर्वभागे लब्धं 2 शेषं 4 षष्ट्या गुणं तच्च 40 द्विशतं तेनैव पञ्चभक्तं लब्धं 48। एवं षष्ट्यंशकल्पनया सावयवाङ्कः 2 खण्डे कृते 48 इति। अस्य वर्गोऽयं 7 50 24 अत्रायं 2 49 वा गृहीतः सावयवाङ्कः। अस्य वर्गोऽयं 7 षट्पञ्चाशत् 1 अयं वा गृहीतः 2 50। अस्य वर्गोऽयं 8 1 40 इति। पुनश्च अग्रे इदानीम् उच्यते अथ 15 अवयवग्रहणेन अष्टाधिकवर्गम् इत्यभिन्नाष्टन्यथा अनुपपत्या 50 ऊनपञ्चाशदधिको अवयवः कश्चित् भवितुमर्हति इति चेन्न। तादृशसूक्ष्मपरम्परया बह्व्यग्रहणेऽपि वर्गे न्यूनताम् अधिकसम्भावनया तदसमत्वात् तेन न कोऽप्यत्रावयवः कल्पयितुमुन्धितो येन वर्गे तु अभिन्नाष्टसमत्वम्। यथा सावयवाङ्कः अ धनं क षष्टिभक्तं
तर्हि अ कभक्तम् अस्य वर्गः अवर्गः। द्वि अ कवर्गः अत्र कवर्गः अयम् अन्त्य अवयव वर्गः। चेत् षष्ठीभक्तः शुध्यति तदैव अन्त्यावयव हानि अर्थात् पूर्णा लब्धि। परन्तु ईदृशः षष्ट्यन्तर्गतो अंकः 30 यतः 30 वर्गः तत्तु 500 इति। अतः 900 षष्ठीभक्तम् तत्र 15 एव। अन्य अंककल्पने नहि षष्ट्या निरग्रा लब्धिः अथ तथा कल्पनया अन्त्यखण्डनाशेऽपि मध्यखण्डम्। तर्हि द्वि आका तत् 16 युक्ते सति, द्वि आ 30 गुणिते सति, 15 युक्ते सति। अत्रेदं षष्ठीभक्तं सत् अत्रत्य पूर्वखण्डं 20 30 गुणितं किं शुद्धमेव। अपरखण्डं तु 15 नहि षष्ट्या विद्यते। अतः उपपन्नं सर्वं यत्र भिन्नाङ्के हरो भाज्यादिकस्तत्र तद्वर्गेऽपि स तदाधिकम् एवेति नात्र तद्भिन्नत्वे अस्माकं विप्रतिपत्तिः। अल्पत्वे तु अपरवर्ति अनयोः अपवर्तितयोः वा भाज्यहारयोः फल्यं तुल्यमिति तावदस्ति। तेन अनपवर्तित अपवर्तित भिन्नाङ्कयोः तुल्य सावयव फलेन तद्वर्गयोरपि तुल्य फलत्वात् भिन्नाङ्क भाज्यहारयोः स्वतो दृढत्वाभावेपि दृढापवर्ताङ्केन पूर्वं दृढत्वं विधाय तद्वर्गे भिन्नत्वम् अभिन्नत्वं वा संभवति इति। स यथा दृढभाज्यस्य खण्डद्वयम् दृढहरणे यावन् निःशेषं भाज्यं तावदेकं शेषमपरं तच्चापि दृढभाज्यवद् दृढम् अन्यथा शेषहरयोः अपवर्तन संभव कल्पनेन दृढहर निःशेष भजनार्ह दृढभाज्यखण्डस्य दृढहर सजातीयत्वेन तस्याप्यपर्तन संभवात् शेष तद्योग रूप दृढभाज्यस्य सर्वथा अपवर्तन संभवेन दृढ़ भाज्य हारयोरपि पुनः अपवर्तन प्रसक्ता तद्दृढत्व सिद्धेर वैश्या अपवृत्तेः इति। यथा किल दृढ़ भाज्यं तदधिकं दृढ़हारेण तदा दृढ़भाज्यः दृढ़हारेण भक्तः तदा लब्धिः धनं शेषं दृढ़हारेण भक्तम्। एवं स्यात् अत्र शेषस्य दृढ़हारम् अस्य च मिथो दृढत्वं यदि नैवं तदा कल्प्यते अपवर्तनाङ्कः तदा शेषः अशेषः इति अनेन गुणिते। तथा दृढ़हारः तत् अंशेन दृढ़हारेण च गुणितः। अतः पूर्वस्वरूपं दृढ़भाज्यं दृढ़हारेण भक्तं लब्धिः धनम् अश इति एकम् एकवर्गः तदपि अंशेन दृढ़हारेण एकवर्गेण भक्ते सति लब्धिः अंशः दृढ़हारः तस्य वर्गैक्यं पुनश्च धनम् अंशेन एकवर्गेण तत्र अंशस्य दृढ़हारस्य च एकवर्गेण भक्ते सति तस्य सूत्रस्य पूर्तिर्भवति। अथास्य खण्डद्वयात्मक दृढ़भाज्यस्य वर्गे संभवन्ति त्रीणि खण्डानि। दृढ़हरेण यावन् निःशेष भजनार्हं तत्तुल्यमेकम् तद्दृढशेष विघ्न घातात्मकं च द्वितीयम् दृढ़शेष वर्गतुल्यं हि तृतीयम्। एवं खण्डत्रयात्मक भाज्यवर्गे प्रत्येक खण्डेषु तद्योगे वा यदि दृढ़हर वर्गेण निःशेष भजनं तर्हि भिन्नत्वेपि मूलाङ्कस्य वर्गे तु अभिन्नत्वं संगच्छते। तथा हि प्रथमखण्डस्य निस्संशयं दृढ़हर वर्ग सजातीयत्वेन तेन तच्छुद्धिः स्यादेव। पुनः द्वितीयखण्डस्यापि कदाचित् यत् तेन शुद्धिः तर्हि तृतीयखण्डस्य दृढावशेषवर्गरूपस्य तद् हराल्पशेषत्वेन दृढ़हर वर्गाल्पत्वात् तच्छुद्धत्वात् शुद्ध्याभावात्
खंडत्रयात्मक दृढ़ भाज्य वर्गे दृढ़ हर वर्गेण नैव तत्र निःशेष भजनम् इति। पुनः क इत्यस्य द्वितीय खंडस्य दृढ़ हर वर्गेण भागे यदि शेषं स्यात् तर्हि तच्छेषस्य तृतीय खंडस्य दृढ़ शेष वर्ग रूपस्य प्रत्येकं दृढ़ हर वर्गेण शुद्ध भावे अपि तद् योगेत्वस्ति निःशेष भजन संभावना इति। अस्य स्पष्ट रूपेण ज्ञानार्थम् उपपत्तिः द्रष्टव्या। दृढ़ भागः इ तद् दृढ़ हारेण गुणिते सति शेषेण योजिते सति वर्गे कृतं दृढ़ भाग वर्गः तर्हि इ दृढ़ हार वर्गेण गुणिते सति द्वि इ इत्यनेन योजिते सति पुनश्च दृढ़ हारेण गुणिते शेषेण गुणिते शेष वर्ग वर्गेण च योजिते सति तदा लब्धि वर्गो विचार्यते। अत्र भाज्यः प्रथम खंडः तर्हि इ वर्गः गुणितं दृढ़ हार वर्गः इदं प्रत्यक्षमेव दृढ़ हार वर्गः अनेन विद्यते। द्वितीयं खंडं तु द्वि इ गुणितं दृढ़हारेण गुणितं शेषेण च इदमेका द्विगुणित दृढ़हर समं तदपि दृढ़हारः अनेन भिद्यते। अथ शेषः न्यूनं दृढ़हारेण अथ शेषवर्गः न्यूनं दृढ़हारवर्गेण अतोऽत्र तृतीय खंडं श वर्गः कथमपि दृढ़हारवर्गेण अनेन नहि छेदितुं शक्यते। अनेन क एतत्पर्यन्तमेव उपपन्नम्। अथ चेत् भाज्य द्वितीय खंडे 12 इ गुणिते दृढ़हार गुणिते शेष गुणिते अस्मिन् दृढ़हार वर्गे अनेन भक्तं शेषं तदा तु तद् द्वितीय खंडं तु इ दृढ़हार वर्गेण गुणिते शेषेण योजिते सति एवं स्यात्। तृतीय खंडं तु शेषवर्गः इत्थमेव अत्र द्वितीय खंडस्य आद्य रेखांकित खंडं दृढ़हार वर्गः अनेन छिन्नं भवत्येव अवशिष्टं शेषं मात्रमिति। तत्र चेत् शेषः शेषवर्गेण योजितः इदमपि दृढ़हार वर्गः अनेन छिन्नं तदाप्यस्ति निःशेष भजन संभावनेति ख पर्यन्तम् उपपन्नम्। ग्रन्थकारः परमियं तदैवं स्यात् यदि द्वितीय खंडोत्थशेषो अनहर वर्ग समः तृतीय खंडात्मको दृढ़शेष वर्गः स्याद् योगे च दृढ़हर वर्ग समत्वेन दृढ़हर वर्गेण संशुद्ध्या दृढ़ भाज्य वर्गे निःशेष भजनं स्यात्। ग तथात्वे दृढ़शेष वर्गस्य शृणु सविस्तां विचारमेनम् इति। वा भा पूर्वोक्ता शेष एकं धनं शेषवर्गेण तर्हि दृढ़हार वर्गः शेषः दृढ़हार वर्गः शेषैकेन ऋणं क्रियते तर्हि तदुत्पद्यते इति। पुनश्च विषयेऽस्मिन् ग्रन्थकारेण किञ्चित् कथितं तदपि अस्माभिः द्रष्टव्यम्। अग्रे च अस्तीह दृढ़हर सजातीयं द्वितीय खंडं तस्यैकादि गुणित दृढ़हर रूपत्वात् दृढ़हर वर्गोपि दृढ़हर सजातीयस्तेन तस्य भागे यच्छेषं तदवश्यं दृढ़हर सजातीयं तदूनहर वर्गोपि दृढ़हर सजातीय एव। तेन एतादृशत्वरूपेण तृतीय खंडस्य कल्पने तद्रूप दृढ़शेष वर्गो दृढ़हर सजातीय सिद्ध्यति। घ साजात्यम् अत्रैकादि गुणित दृढ़हर रूपत्वात् प्रवर्तेतु नीचव संयुक्तः। तथा हि तावत् हर सजातीयस्य तृतीय खंडस्य अवर्गत्वे तत्तुल्यत्वेन दृढ़शेष वर्गे बाधित एव। तत्र द्वितीय खंडं द्वि इ शेषगुणितं दृढ़हार गुणितं च अत्र द्वि इ शेषः इ तुल्यः द्वितीय खंडः इ दृढ़हार गुण्यः। अत्र चेत् इ अधिकं दृढ़हारेण तदा इ एकवर्गः धनं दृढ़हारः दृढ़हारेकवर्गः तेन भक्तः तदा ल धनं शेषैकेन दृढ़हारेण दृढ़हारैक्यवर्गेण च भक्तम्। इ वर्गः गुणितं दृढ़हारेण तर्हि ल गुणितं दृढ़हारवर्गेण शेषवर्गेण इत्यनेन तुल्यम्। पुनश्च इ एकमिति तत् गुणितं दृढ़हारेण तर्हि ऋणं कृतं
ल गुणितं दृढहार वर्गेण तर्हि शेषः इत्यवशिष्यते। पुनश्च दृढहारः इ ऋणं ल गुणितं दृढहारेण क्रियते तर्हि शेषः अवशिष्यते। अनेन स्पष्टं भाज्य द्वितीय खण्डोत्थ शेषं दृढ़ सजातीयमिति घ पर्यन्तम् उपपन्नम्। अथैवं द्वितीय खण्डोत्थ शेषोनितस्य दृढहर वर्गस्य तुल्यं चेत् भाज्यस्य तृतीय खण्डं शेषवर्गः तदा अस्य च प्रत्यक्ष वर्ग व्यपयत्वात् द्वितीय खण्डोत्थ शेषोन दृढ वर्गस्य अवर्ग संभवात्तयोः असाभ्य प्रसंगापत्य स्फुटमेव। क्षेत्र प्रदर्शनं किंचित् द्रष्टव्यं। वर्गाः वर्गमूलम् चत्वारि चतुर्णां वर्गमूलं 2 नवानां वर्गमूलं 3 एकाशीते वर्गमूलं 9 षण्णवतितम एकशतस्य वर्गमूलं 4 इति। भास्कराचार्यस्य लीलावत्यां यत् कथनं तत् त्यक्त्वान्त्याद्विषमात् कृतिं द्विगुणयेन मूलं समेत धृते व्यक्त्वा लब्धकृतिं तदाद्विषमात् लब्धं द्विनिघ्नं न्यसेत् पंक्त्यां षड्भक्तां पंक्तिहृते समेन्न विषमात् व्यक्त्वाप्त वर्गं फलं पंक्त्यां तद्विगुणं न्यसेदिति मुहुः पंक्तेर्दलं स्यात् पदम्। अर्थात अन्त्या विषमात् कृतं व्यक्त्वा मूलं द्विगुण एव तद्धृते समे लब्धकृत्यं तदाद्विषमात् व्यक्त्वा लब्धं द्विनिघ्नं पंक्त्यां न्यसेत् समे पंक्तिहृते अन्य विषमात् आप्तवर्गं फलं व्यक्त्वा तद्विगुणं पंक्त्यां न्यसेत् इति मुहुः क्रिया कार्या तदा पंक्तेः फलं पदं स्यात्। इदानीं वर्गमूलं पदमिति अंकात्मकं वर्गाङ्काः रेखात्मकम् अवर्गाङ्काः इति पूर्वमपि कथितम्। मूलं तावत् द्विविधं रेखात्मक अंकात्मकं चेति तत्र रेखात्मकं मूलं येषां ते तु अवर्गाङ्काः अंकात्मकं मूलं येषां ते तु वर्गाङ्काः यथा 1 4 9 16 25 इति। अंकात्मकं येषां मूलं विद्यते भूवेदनवादयः ते तु वर्गाङ्काः 2 3 5 एतावन्ति एव। इमे विषयाः कथिताः। पुनः अस्य पाठस्य सारांशिका। प्रथमं समद्विघातः कृतिरुच्यते अर्थात् 8 इत्यस्य वर्गः चतुष्षष्टिरिति। द्वितीयं मूलं नाम वर्गमूलं द्विविधं भवति रेखात्मकम् अंकात्मकम्। रेखात्मकं मूलं येषां ते तु अवर्गाङ्काः 2 3 5 अंकात्मकं मूलं येषां ते तु वर्गाङ्काः भूवेदनवादयः। तृतीयं अन्त्याद् विषमात् कृतं व्यक्त्वा मूलं द्विगुणयेत् तद्धृते समे लब्धकृतं तदाद् विषमात् व्यक्त्वा लब्धं द्विनिघ्नं पंक्त्यां न्यसेत् समे पंक्तिहृते अन्य विषमात् आप्तवर्गं फलं व्यक्त्वा तद्विगुणं पंक्त्यां न्यसेत् इति मुहुः क्रियाकार्या तदा पंक्ते दलं पदं स्यात्। अग्रिमम् अत्र तावत् कल्प्ये अवर्गाङ्कः अ किल रेखात्मकं तावत् पदं प अस्य आसन्नमूलं तु क परन्तु अत्र क इति न्यूनं प इत्यनेन अतः कारणं क पारिणम् इ इत्यनेन। अत्र विचार्यते अ कवर्गेण भक्ते सति प एवं स्यात् इति एतावत् पूर्वमेव कथितमस्ति भवद्भिः तत्र पाठे द्रष्टव्यम्। अतोऽत्र आसन्नपद तल्लब्ध्योश्च योगार्धं वास्तवपदादधिकं पूर्वासन्नपदापेक्षया अग्रे पूर्वासन्नपदापेक्षया निकटवर्ती च अतएव तत् सूक्ष्मं भविष्यति। तथा च पुनः तावत् सूत्ररीत्या अस्माभिः यत् पूर्वं प्रतिपादितं तस्य एव दर्शनं भवद्भिः कर्तव्यम् इति एतावदुक्त्वा अहं विरमामि। धन्यवादः।